ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता सप्तमोऽध्यायः सप्तमोऽध्यायः ज्ञानविज्ञानयोगः ज्ञान विज्ञान योगः। श्री भगवानुवाच श्री भगवानुवाच पुण्यो गंधः पृथिव्यां च पुण्यो गंधः पृथिव्यां च तेजश्चास्मि विभावसौ तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु तपश्चास्मि तपस्विषु पुण्यो गंधः पृथिव्यां च तेजश्चास्मि विभावसौ पुण्यो गंधः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु पुण्यो गंधः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु पुण्यो गंधः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् तेजस्तेजस्विनामहम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं बलवतां चाहम् बलं बलवतां चाहम् कामराग विवर्जितम् कामराग विवर्जितम् धर्मा विरुद्धो भूतेषु धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ कामोऽस्मि भरतर्षभ बलं बलवतां चाहं कामराग विवर्जितम् बलं बलवतां चाहं कामराग विवर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ बलं बलवतां चाहं कामराग विवर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ बलं बलवतां चाहं कामराग विवर्जितम् धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा ये चैव सात्विका भावा राजसास्तामसाश्च ये राजसास्तामसाश्च ये मत्
मत्त एवेति तान् विद्धि नत्वहन्तेषु ते मयि ये चैव सात्विका भावा राजसास्तमसाश्च ये मत्त एवेति तान् विद्धि नत्वहन्तेषु ते मयि ये चैव सात्विका भावा राजसास्तमसाश्च ये मत्त एवेति तान् विद्धि नत्वहन्तेषु ते मयि ये चैव सात्विका भावा राजसास्तमसाश्च ये मत्त एवेति तान् विद्धि नत्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैः एभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम् हरिः ॐ तत्सत् हरिः ॐ तत्सत्।